सर्वेऽपि गोपाभयविस्मयान्ताः त्वत्पातितं घोरपिसा च देहं देहोर्विदुरेथ कुठारकृतम् त्वत्पीतपूतस्तनतच्छरीरात् समुच्चलन्नुच्चतरोहि धूमः शङ्कामधादागरवः किमेष किम् चान्दनो गौल्गुलवो धवेति मदङ्गसङ्गस्य फलं न दूरे क्षणेन तावद्भवतामपि स्यात् इत्युल्लपन् वल्लवतल्लजेभ्यस्त्वं पूतनामातनुधाः सुगन्धिं चित्रं पिशाच्यानहतः कुमारश्चित्रं पुरैवा सौरिणेदम् इति प्रशंसन् किल गोपलोको भवन्मुखालोकरसेऽन्यमाक्षीत् दिने दिनेथ प्रतिवृद्धलक्ष्मी सेतो व्रजोऽयं भवन्निवासादयि वासुदेव प्रमोदसान्द्रः परितो विरेजे गृहेषु ते कोमलरूपहास मिथः कथा संकुलिताः कमन्यः वृत्तेषु कृत्येषु भवन्निरीक्षा समागताः प्रत्यहमत्यनन्दन् अहो कुमारो मयि दत्तदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन येह्येहि मामित्युपसार्यपाणिं त्वयि स किं किं न कृतं वधूभिः भवद्वपुःस्पर्शनकौतुकेन करात्करं गोपवधूजनेन नीतस्त्वमाताम्रसरोजमाला व्यालं विलोलम्बतुलामलासीः निपाययन्ति स्तनमङ्कगं त्वां विलोकयन्ति वदनं हसन्ति दशां यशोदा कथमां न भेजे ತಾಶಿ ಹೇಗನ್ ಮಾಂ ಗೋಪಿಕಲ ಆನಂದ ಹೇಲಾ ನವಕ ಸು ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಗೋವಿಂದ್ರೀಮನ್ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ನಡವ ದಶಕ ಶಕಟಾಸುರ ವಧ ಕದಾಪಿ ದಿನೇ ತವ ಪ್ರಭೋ निमन्त्रितज्ञातिवधूमहीसुरा ज्ञाति वधू महीसुरा महानसस्त्वां सविधे निधाय सा, सा महानसाधौ ववृते व्रजेश्वरी ततो भवत्राणनियुक्तबालकप्रभीतिसंक्रन्दनसङ्कुलारवैः विमिश्रमस्राविभवत्समीपतः परिस्फुटद्दारुचटच्चटारवः ततस्तदा कर्णनसम्भ्रमश्रम प्रकम्पि वक्षो जभरा व्रजाङ्गनाः भवन्तमन्तर्ददृसु समन्ततो विनिष्पतद्दारुणदारुमध्यगं शिशोरहो किं किमबू किमब किमभूदिति द्रुतम् प्रधाव्यनन्दः पशुपाश्च भूसुराः भवन्तमालोक्य यशोदयाधृतं समाश्वसन्नश्रुजलार्द्रलोचनाः कस्को नु कौतस्कुतयेष विस्मयो विसङ्कटं यच्छकटं विपाटितं न कारणं किञ्चिदिहेति ते स्थिताः स्वनासिका दत्तकरास्त्वदीक्षकाः कुमारकस्यास्य पयोधरार्थिनः प्ररोदने लोलपदाम्बुजाहतं मया मया दृष्टमनो विपर्यगादिति सते पालकबालकाजगुः भिया तदा किञ्चिदजानतामिदं कुमारकानामतिदुर्घटं वचः भवत्प्रभावा विदुरैरितं मनागि वा किमिदम् प्रवालताम्रं किमिदं पदं क्षतं सरोजरं यौनु करौ विराजितौ इति प्रसर्पत्करुणातरङ्गितास्त्वदङ्गमापस्पृशुरङ्गनाजनाः अये सुतं देहि जगत्पतेः कृपातरङ्गपातात् परिपातमध्यमे इति स्म संगृह्य पिता त्वदङ्गकं मुहुर्मुहुः श्लिष्यति जातकण्टकः अनो निलीनः किलहं तुमागतः सुरारिरेवं भवता विहिंसितः रजोऽपि नो दृष्टममुष्य तत्कथं सशुद्धसत्त्वे त्वयि प्रपूजितैस्तत्र ततो द्विजातिभिर्विशेषतो लम्बितमङ्गलाशिषः व्रजं निजैर्बाल्यरसैर्विमोहयन् रुजां मे ಶೇಕಟಾಸುರವಧಕ್ರೀಮನ್ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ನಲೂ ದಶಕ ತೃಣಾವರ್ತ ಸಂಹಾರು ಮರುತ್ ಪುರನಾಥ गाढाधिरूढगरिमाणमपारयन्ति मा माता निधाय शयने किमिदं वतेति ध्यायन्त्यचेष्टत गृहेषु निविष्ट शङ्का तावद्विदूरमुपकर्णितघोरघोष व्याजृम्भिपांसु पटली परिपूरिता वा सह किल दैत्यवरस्तृणावर्ताख्यो जहारजनमानसहारिणं त्वाम् उद्दामपां सुतिमिराहृत दृष्टिपाते द्रष्टुं किमप्यकुशले पशुपाललोके हा बालकस्य किमिति त्वदुपां तमाप्ता माता भवन्तमविलोक्य मा भृशं रुरोद तावत् च दीनमूर्तिः भारपरिधारणलूनवेगः सङ्कोचमाप तदनुक्षतपांसुघोषे घोषे व्यतायत भवज्जननीनिनादः रोधोपकर्णनवसादुपगम्यगेहं क्रन्दत्सुनन्दमुखगोपकुलेषु दीनः मुमुक्षुः त्वय्य प्रमुञ्चति पपात वियत्प्रदेशात् रोदाकुलास्तदनुगोपगणा बहिष्ठपाषाण पृष्ठभुवि देहमतिस्थविष्ठं प्रैक्षं तनिपतं तममुष्य वक्षस्य क्षीणमेव च भवन्तमलं हसन्तम् ग्रावप्रपातपरिपिष्टगरिष्ठदेहभ्रष्टासु दुष्ट दनुजोपरिधृष्टहासम् आज्ञानमम्बुजकरेण भवन्तमेत्य वरादिव नीलरत्नम् एकैकमाशु परिगृह्य निकामनन्दं नन्दादिगोपरिरब्धविचुम्बिताङ्गम् आदातु कामपरिशङ्कितगोपनारी हस्ताम्बुजप्रपतितं प्रणुमो भवन्तं भूयोऽपि किं कृणुमः प्रणतार्तिहारी गोविन्द एव परिपालयतात् नः इत्यादि मातरपितृप्रमुखैस्तदानीं सम्प्रार्थितस्त्वदवनाय विभो त्वमेव वातात्मकं दनुजमेव मयि प्रधुन्वन् वातोद्भवान् मम गदान् किमु नोधुनोषि किं वा करोमि पुनरप्यनिलालयेश निःशेषरोगशमनं मुहुरर्धये त्वाम् తృణావర్త సంహారము అను నలభై సమాప్తము నారాయణ నారాయణ శ్రీమన్నారాయణ నారాయణ గోవింద నారాయణ లక్ష్మీ నారాయణ నారాయణ గోవింద నవది నాలుగో దశకము శ్రీకృష్ణునకు జాత కర్మాది సంస్కారములు గూఢం తే నిష్క్రియస్య సంస్కారాన్ हृद्गत होरातत्त्वो गर्गमुनिस्त्वद्गृहं विभो गतवान् नन्दोथ नन्दितात्मा वृन्दिष्ठं मानयन्नमुं यमिनां मन्दस्मितार्द्रमुचे त्वत्संस्कारान् विधातुमुत्सुकधीः यदुवंसाचार्यत्वात् सुनिभृतमिद कार्यमिति कथयन् का गर्गो निर्गतपुलकश्चक्रे तव साग्रजस्य नामानि कथमस्य नाम कुर्वे सहस्रनाम्नो ह्यनन्तनाम्नो वा इति नूनं गर्गमुनिश्चक्रे तव नाम नाम रहसि विभो कृषिधातु णकाराभ्यां सत्तानन्दात्मतां किलाभिलपत् जगदघकर्षित्वं वा कथयदृशिः कृष्णनाम ते व्यतनोत् अन्याश्च नाम भेदान् व्याकुर्वन्नग्रजे च रामादीन् अतिमानुषानुभावं जगद पित्रे स्निह्यति यस्तव पुत्रे मुह्यति सन मायिकैः पुनः शोकैः दृह्यति यः स तु नस्येदित्यवदत्ते महत्वं ऋषिवर्यः जेष्यति बहुतरदैत्यान् नेष्यति निजबन्धुलोकमलपदं श्रोष्यति सुविमलकीर्तिः अस्येति भवद्विभूतिं ऋषिरुचे अमुनैव सर्वदुर्गं तरितास्थ कृतास्थमत्र तिष्ठध्वं हरिरेवेत्य नभिलपि हरिरेवेत्य मुनिः गर्गेथ निर्गतेऽस्मिन् नन्दित नन्दादिनन्द्यमानस्त्वं मद्गदमुद्गतकरुणो నిర్గమయ శ్రీ మరుత్పురాధీస శ్రీకృష్ణుకు జాతకర్మాది సంస్కారములు అను నలభై నాలుగవ దశకము సమాప్తము నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద నారాయణ నారాయణ గోవింద లక్ష్మీ నారాయణ నారాయణ గోవింద నలబై ఐదవ దశకము శ్రీకృష్ణుని బాల్య క్రీడలు अयि सबलमुरारे पाणिजानुप्रचारैः किमपि भवनभागान् भूषयन्तौ भवन्तौ चलितचरणकम्जौ मञ्जुमञ्जीरसिञ्जा श्रवणकुतकभाजौ चेरतुश्चारुवेगात् मृदु मृदु विहसन्तावुन्मिष दन्तवन्तौ वदनपतितकेसौ भुजगलितकरान्तव्यालगत्कङ्कणाङ्कौ मतिमहरतमुच्चैः पश्यतां विश्वनृणाम् अनुसरति जनौघे कौतुकव्याकुलाक्षे किमपि कृतनिनादं याः सन्तौ द्रवन्तौ वलितवदन पृष्ठतो दत्तदृष्टि किमिव न विदधाथे कौतुकं वासुदेव द्रुतगतिषु पतं उद्धितौ लिप्तपङ्कौ दिवि मुनिभिरपङ्कैः सस्मितं वन्द्यमानौ द्रुतमथजननीभ्यां सानुकम्पं गृहीतौ मुहुरपि परिरब्धौ द्राग्युवां चुम्बितौ च धारयन्ती भवन्तं तरलमति यशोदास्तन्यदा धन्यधन्या कपटपशुप मध्ये मुग्धहासाङ्कुरं ते दशनमुकुलहृद्यं वीक्ष्य वक्त्रं जहर्ष तदनुचरणचारी दारकैः साकमारात् निलयततिषु खेलन् बालचापल्यशाली भवनसुखबिडालान् वत्सकांश्चानुधावन् कथमपि कृतहासैर्गोपकैर्वारितो भूः हलधरसहितस्त्वं यत्र यत्रोपयातो तत्रैव गोप्यः विगलितगृहकृत्य विस्मृतापत्यभृत्याः मुरहरमुहुरत्यन्ताकुला नित्यमासन् प्रतिनवनवनीतं गोपिका दत्तमिच्छन् कलपदमुपगायन् कोमलं क्वापि नृत्यन् सदयुवतिलोकैरर्पितं सर्पिरश्नन् वचन नवविपक्वं दुग्धमप्यापिबस्त्वम् मम खलु बलिगेहे याचनं जातमास्ताम् इह पुनरबलानामग्रतो नैव कुर्वे इति विहितमतिः किं देव सन्त्यद्य ययाच्ञां दधि घृतमहरस्त्वं चारुणा चोरणेन तव घोषयोषा अभजत हृदि रोषो नावकाशं न शोकः हृदयमपि मुषित्वा हर्ष सिन्धौ न्यथास्त्वं समम समयरोगान् वातगेहाधिनाथ श्रीकृष्णनि बाल्यक्रीडलो दशकं समाप्तम् ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಶ್ರೀಮನ್ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ